वदामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरं संस्कृतस्य प्रसाराय नैज्यं सर्वं ददाम्यहं संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरं संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरं वन्दे संस्कृतमातरम्। हरिः ओं श्री गुरुभ्यो नमः। हरिः ओं। वेदवैद्ये परे पुंसि जाते दशरथमजे वेदः प्राचेदशादासीत् साक्षाद् रामायणात्मना पूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखां वन्दे वाल्मीकिकोकिलम् देवताभ्यो वरं प्राप्य समुत्थाप्य च वानरान् अयोध्यां प्रस्थितो रामः पुष्पकेण सुहृदतः भरद्वाजाश्रमं गत्वा रामः सत्यपराक्रमः भरतस्यान्तिकं रामः हनुमन्तं व्यसर्जयत् पुनराख्यायिकं जल्पन् सुग्रीवसहितः सदा पुष्पकं तत्समारुह्य नन्दिग्रामं ययौ तदा नन्दिग्रामे जटां हित्वा भ्रातृभिः सहितो नगः रामः सीताम् अनुप्राप्य राज्यं पुनराप्तवान्। धन्यवादः महोदय। उत्तमं, महान् सन्तोषः। अहम् इदानीं शेर् करोमि। दूरीकरोति दुरितं इमलीकरोति चेतश्चिरन्तनमगं चुलिकीकरोति भूतेषु किञ्च करुणां बहुलीकरोति सत्सङ्गतिः कथय किं न करोति पुंसाम्। दूरीकरोति दुरितं विमलीकरोति चेतः चिरन्तनम् अगं चुलिकीकरोति भूतेषु किंच करुणां बहुलीकरोति सत्संगतिः कथय किं न करोति पुंसाम्। दूरीकरोति इति तद् अपहरति, दूरीकरोति। दुरितम् इत्युक्ते दुर्चिन्तनं। विमलीकरोति शुद्धीकरोति चेतः अस्माकं चित्तम्। अनन्तरम् अगम्, अगम् इत्युक्ते पापं, चिरन्तनम् अगम्, बहुकालात् सञ्जित पापं चुलिकीकरोति, दूरीकरोति, नाशयति। भूतेषु किञ्च करुणां बहुलीकरोति, अत्र अनुकम्पा, भूतेषु अन्य प्राणिषु अनुकम्पां बहुलीकरोति अथवा उत्पादयति। एतत् सर्वं संगतिः करोति, सज्जनानां संगतिः, तैः सह वासः, तैः सह सम्पर्कः, एतत् सर्वं करोति पुंसां मनुष्याणाम्। अनन्तरं कवि वदति किं न करोति, सर्वं करोति, तत्सङ्गतिः, उत्तमजनानां सम्पर्कः सर्वं करोति इति सुभाषितकारः वदति। सज्जनानां सहवासः अस्मान् रक्षति विभिन्नैः प्रकारैः। अस्माकं मनसि उत्पन्नानि दुष्टचिन्तनानि नाशयति, मनः स्वच्छीकरोति, अस्माभिः पूर्वं कृतं पापं न्यूनीकरोति, प्राणिषु अधिकं दयाभावम् उत्पादयति, सत्सङ्गतिः अस्माकं मङ्गलाय सर्वं करोति। अत्र पुस्तके अन्वयः अस्ति, अहं पठामि। सत्सङ्गतिः दुरितं दूरीकरोति, चेतः विमलीकरोति,
चिरन्तनम् अगं चुलिकीकरोति किंच भूतेषु करुणां बहुलीकरोति कथय तत्संगतिः पुंसां किं न करोति। तत्संगतिः सज्जनानां सहवासः दुरितम् इत्युक्ते पापकृत्यम् अथवा पापचिन्तनं दूरीकरोति निवारयति। चेतः इत्युक्ते मनः अथवा चित्तं विमलीकरोति शुद्धीकरोति स्वच्छं करोति। चिरन्तनं पूर्वकृतं पुरातनम् अगम् इत्युक्ते पापं चुलिकीकरोति न्यूनीकरोति। किंच अपि च भूतेषु प्राणिषु करुणां दयां बहुलीकरोति अधिकं भवति। कथय वद सत्संगति सज्जनानां सहवासः पुंसाम् अत्र पुरुषाणां महिलानां किं न करोति इत्युक्ते सर्वं करोति इति अर्थः। तात्पर्यं लोके सर्वेषां जनानां स्नेहिताः भवन्ति एव। तेषु स्नेहितेषु सज्जनानां संख्या तु न्यूना एव। यतः स्वार्थपराः एव अधिकाः सन्ति लोके। तथापि अस्माभिः सज्जनानां सहवासः एव करणीयः इति वदन् सुभाषितकारः तत्र कारणमपि वदति। सज्जनानां सहवासेन पुरुषाणां मनसि स्थिताः दुष्टाः विचाराः दूरं गच्छन्ति। मनः शुद्धं भवति। पुराकृतं पापमपि भस्म भवति। अपि च प्राणिनां विषये दया अधिका भवति। अतः सज्जनानां स्नेहः मनुष्याणां किं वा न करोति अर्थात् सर्वविधानि मङ्गलानि अपि जनयति इति सुभाषितकारः वदति। अत्र किमपि सन्देहः अस्ति वा? किमपि पदं न जाने अथवा अर्थबोधनम् आवश्यकम् अस्ति चेत् कृपया पृच्छतु, नो चेत् वयम् अग्रे गच्छामः। सज्जनस्य अथवा सज्जनानां सम्पर्केण कः लाभः इति अत्र सुभाषितकारः वदति। अग्रिमसुभाषितं पठामः। किं चन्द्रमा प्रत्युपकारलिप्सया करोति गोपी कुमुदावबोधं स्वभाव एवोन्नत चेतसां सतां परोपकार व्यसनं हि जीवितं। किं चन्द्रमाः प्रत्युपकारलिप्सया करोति गोभिः कुमुदावबोधं स्वभावः एव उन्नतचेतसां सतां परोपकार व्यसनं हि जीवितम्। अत्र चन्द्रमाः इत्युक्ते चन्द्रः प्रत्युपकारलिप्सया, लिप्सा इत्युक्ते डिसैर् आफ् गेटिंग आर् रीगैनिंग इति अर्थे भवति। प्रतिफलं किम् इति चिन्तनं लिप्सा। गोभिः, गोशब्दः एव, गोभिः इत्युक्ते अत्र किरणैः। कुमुदं, कुमुदपुष्पं रात्रिकाले यदा चन्द्रोदयः भवति तदा विकसति अल्लि। व्यसनं, व्यसनम् इत्युक्ते अटाच्मेंट, डिवोशन, पैशन, तेषाम् आसक्तिः, तदेव व्यसनं। चिन्तनं सर्वं तत्र एव भवति, तद् व्यसनं। जीवितं, लैफ्। अत्र सामान्यतः चन्द्रः स्वस्य किरणैः किमपि प्रत्युपकारस्य अपेक्षां विना कुमुदपुष्पाणि विकासयति। एतत् उत्तमं कार्यं चन्द्रः सहजतया करोति।
तादृशमेव सत्पुरुषाणां जीवनमपि परोपकारार्थम् एव भवति। महाजनाः प्रतिफलस्य अपेक्षारहितेन मनसा अन्येभ्यः परोपकारं कुर्वन्तः जीवन्ति। अन्वयं पठामः, पुस्तके अस्ति। चन्द्रमाः गोभिः कुमुदावबोधं प्रत्युपकारलिप्सया करोति किम्? उन्नतचेतसां सतां स्वभावः एव सः। तेषां जीवितं परोपकारव्यसनं हि। तेषां जीवितं परोपकारव्यसनं हि एक फिल्लर्। चन्द्रमाः इत्युक्ते चन्द्रः, गोपिः इत्युक्ते किरणैः, कुमुद अवबोधं, कुमुदस्य विकासनं, ब्लूमिङ्ग्। ततां सत्पुरुषाणां जीवनं परोपकाररूपेण व्यसनेन इत्युक्ते तदेव तेषां चिन्तनं, तत्रैव तेषाम् आसक्तिः, तदेव तेषां पैशन् इति कविः वदति, सुभाषितकारः वदति। तात्पर्यं, चन्द्रः स्वकिरणैः कुमुदपुष्पाणि विकासयति, किन्तु एतानि कुमुदपुष्पाणि मम प्रत्युपकारं कुर्वन्तु इति इच्छा तस्य मनसि कदापि न भवति। सः तु अतीव सहजरूपेण तत् कार्यं करोति। एतादृशः परोपकारः उदारचित्तानां महात्मनां स्वभावः एव भवति। परोपकाररूपं व्यसनं सर्वदा तेषां जीवने भवति एव। कस्माच्चिदपि प्रत्युपकारस्य निरीक्षाम् अकृत्वा एव ते स्वभावसहजया प्रवृत्त्या सर्वेषाम् अपि उपकारं कुर्वन्ति। जनाः उपकारं कुर्वन्ति, एषः अहम् उपकारं करोमि चेत् एषः मम कृते किं प्रत्युपकारं करोति इति चिन्तनमेव तेषां न भवति। अतः अत्र दृष्टान्तमपि दर्शितमस्ति। अत्र किमपि सन्देहः अस्ति वा? किमपि पदस्य अर्थबोधनम् आवश्यकं चेत् अथवा भावार्थं सम्यक् न अवगतम् इति चेत् कृपया पृच्छतु। नो चेत् वयं महोदय प्रवृत्त्या इत्युक्ते किं महोदय? प्रवृत्त्या स्वभावसहजया प्रवृत्त्या सर्वेषाम् अपि उपकारं कुर्वन्ति किल? बै नेचर् इत्यर्थे, बै नेचर्, सहजभावेन इति एव अर्थः। प्रवृत्ति तस्यां तादृश एव तेषां प्रवृत्तिः इत्युक्ते बै नेचर्, देर् नेचर्। अन्य अस्तु, अग्रे गच्छामः वा? व्याधितस्यार्थहीनस्य देशान्तरगतस्य च नरस्य शोकदग्धस्य सुहृद्दर्शनम् औषधम्। व्याधितस्य अर्थहीनस्य देशान्तरगतस्य च नरस्य शोकदग्धस्य सुहृद्दर्शनम् औषधम्। सामान्य अर्थः, रोगेन दुःखेन च पीडितस्य निर्धनस्य अटनार्थं विदेशं गतस्य च मनुष्यस्य मनसि भीतिः, निरुत्साहः इत्यादयः भावाः कदाचित् उद्भवन्ति एव। तस्मिन् समये स्वस्य मित्रस्य दर्शनं
एतान् निराशाभावान् औषधवत् दूरीकरोति, मनसि धैर्यं सन्तोषं च उत्पादयति। अन्वयः व्याधितस्य अर्थहीनस्य देशान्तरगतस्य शोकदग्धस्य च नरस्य सुहृद्दर्शनम् औषधम्। व्याधितस्य इत रोगेण पीडितस्य, अर्थहीनस्य च धनहीनस्य धनरहितः, देशान्तरम् इत्युक्ते अन्यदेशं विदेशं, शोकेन दग्धः पीडितः दुःखेन, सुहृद् सुहृद् इत्युक्ते मित्रं, मित्रदर्शनम् औषधम्। अस्तु, तात्पर्यं प्रायः लोके सर्वेषामपि स्नेहिताः भवन्ति एव, बान्धवाः बहवः स्युः। नाम नाम एक अव्ययम् अस्तु इत्यर्थे, बान्धवाः बहवः स्युः। तथापि मित्राणि सन्ति चेत् एव तस्य नरस्य जीवनं सुखी जीवनम्। यतः यस्य मित्राणि भवन्ति तस्य जीवने सर्वविध सौख्यम् अपि भवति। मनुष्यस्य कष्टसमये मित्रं सान्त्ववचनैः अन्येन प्रकारेण वा साहाय्यम् आचरति। तत्रापि रुग्णावस्थायां, दारिद्र्यदशायां, देशान्तरनिवासप्रसङ्गे, दुःखावस्थायां च यदि मित्राणां दर्शनं भवति तर्हि तत् औषधमिव सर्वमपि कष्टं दुःखं च परिहरति। परिहरति इत्युक्ते दूरीकरोति। वाक्यं तु बृहत् अस्ति, किन्तु सामान्यपदानि एव। अत्र सुभाषितकारः किं वदति इत्युक्ते मित्रम् आवश्यकं। यदा अस्माकं शरीरे रोगः भवति, वयं यदा दुःखितः भवामः अथवा अन्यदेशे वासं कुर्मः, तादृशसमये अत्र मित्रदर्शनम् औषधवत् भवति, अस्माकम् उत्साहं वर्धयति इति सः वदति। तद् वयमपि जानीमः। अत्र किमपि सन्देहः अस्ति वा? अस्तु, सन्देहः नास्ति चेत् अग्रिमसुभाषितं पठामः। सुहृद्भिराप्तैः असकृत् विचारितं, स्वयं च बुद्ध्या प्रविचारिताश्रयं, करोति कार्यं खलु यः स बुद्धिमान्, स एव लक्ष्म्या यशसां च भाजनम्। सुहृद्भिः आप्तैः असकृत् विचारितं, स्वयं च बुद्ध्या प्रविचारिताश्रयं, करोति कार्यं खलु यः सः बुद्धिमान्, सः एव लक्ष्म्याः यशसां च भाजनं। भाजनम् इत्युक्ते पात्रं, तस्य योग्यता अस्ति इत्यर्थे भवति। सामान्य अर्थः यः मित्रैः सह स्वस्य हितं चिन्तयद्भिः स्वजनैः सह स्वयं स्वबुद्ध्या च बहुवारं सम्यक् विचार्य किमपि कार्ये प्रवृत्तः भवति, सः एव बुद्धिमान्। तादृशः बुद्धिमान् मनुष्यः जीवने सम्पदं यशः च निश्चयेन प्राप्नोति। अन्वयः यः सुहृद्भिः, सुहृद्भिः इत्युक्ते सुहृत् इत्युक्ते मित्रम्, आप्तः इत्युक्ते रिलेटिव्। सुहृद्भिः यः सुहृद्भिः आप्तैः असकृत्, असकृत् इत्युक्ते बहुवारं पुनः पुनः विचारितं,
स्वयं बुद्ध्या प्रविचारिताश्रयं च कार्यं करोति सः खलु बुद्धिमान् सः एव लक्ष्म्याः यशसां च भाजनं सुहृद्भिः मित्रैः आप्तैः हितैषिभिः अस्माकं हितं ये इच्छन्ति अथवा आप्तः ते स्वस्य रिलेटिव् इति अर्थेभिः आप्तः असकृत् इत्युक्ते बहुवारम् अनेकवारं विचारितं विचार्य अनन्तरं स्वस्य बुद्ध्या च प्रविचारित आश्रयं तत्सर्वं सम्यक् विचार्य अनन्तरम् एक निर्णयं करोतु तादृशं यः करोति सः एव बुद्धिमान् तस्य कृते लक्ष्मीः नित्यति तस्य कृते धनं भवति धनवर्धनं भवति अनन्तरं यशः वर्धनं भवति इति कविः वर्णयति तात्पर्यं कस्यचित् कार्यस्य आरम्भे सर्वैः तस्य कार्यस्य साधकं बाधकं च विचारणीयं तदर्थम् आरम्भे मित्रैः सह आलोच्य हितैषिभिः सह सम्मन्त्र्य पुनः आलोच्य कार्यारम्भः करणीयः अपि च सर्वेषाम् अभिप्रायान् श्रुत्वा ततः स्वयमपि कार्यविषये आलोच्य अग्रे गन्तव्यम् एवं यः कार्यम् आरभते सः सम्पदमपि प्राप्नोति यशसः पात्रमपि भवति इत्यत्र नास्ति संशयः सुभाषितकारः किं वदति किमपि वयं कार्यं कुर्मः किमपि व्यापारं कुर्मः अथवा किमपि भवतु सम्यक् तस्य विषये चिन्तनम् आवश्यकं डेटा सङ्ग्रहणम् आवश्यकं तदनन्तरम् अनलैस् करणीयं तस्य प्लस् मैनस् सर्वं द्रष्टव्यम् अनन्तरं केवलम् अस्माकं बुद्धिः इति न मित्रैः सह चर्चा करणीया अनन्तरम् अस्माकं बन्धुभिः सह चर्चां कृत्वा पूर्णतया वयमपि स्वस्य अनुभवम् अथवा अन्यरीत्या तस्मिन् विषये विचार्य कार्ये प्रवृत्ताः भवामः चेत् निश्चयेन तत्र फलप्राप्तिः भवति फलप्राप्तिः अस्ति इति कारणात् तत्र धनं मिलति यशः मिलति सर्वं मिलति अतः झटिति किमपि एककार्ये वयं प्रवृत्ताः न भवामः इति सुभाषितकारः वदति अत्र किमपि सन्देहः अस्ति वा सन्देहः अस्ति चेत् कृपया पृच्छतु नो चेत् वयम् अग्रिमसुभाषितं प्रति गच्छामः मरणं प्रकृतिशरीरिणां विकृतिजीवितमुच्यते बुधैः क्षणमप्यवतिष्ठते श्वसन् यदि जन्तुर्ननु लाभवानसौ मरणं प्रकृतिः शरीरिणां विकृतिः जीवितम् उच्यते बुधैः क्षणमपि अवतिष्ठते श्वसन् यदि जन्तुः ननु लाभवान् असौ सामान्य अर्थः मनुष्याणां प्राणिनां च मरणं निश्चितमेव मरणमेव स्वभावः किन्तु जीवनम् अनिश्चितम् अतः यावत् पर्यन्तं वयं जीवामः तावान् कालः अस्माकं भाग्यम् इति मत्वा सन्तोषेण जीवामः अस्माकं जीवनं सार्थकं कुर्मः अन्वयः शरीरिणां मरणं प्रकृतिः नेचर जीवितं विकृतिः इति बुधैः उच्यते
जीवितं प्रकृतिः न, जीवितं विकृतिः, प्रकृतिः मरणमेव। अतः यदि जन्तुः क्षणमपि श्वसन् अवतिष्ठते तर्हि असौ ननु लाभवान् भवति। शरीरिणां देहिनां प्राणिनाम् इति अर्थे मरणं मरणं प्रकृतिः स्वभावः। जीवितं जीवनं विकृतिः विकारः, स्वभावः न विकारः। कदा अस्माकं श्वासः गच्छति इति वयं न जानीमः। प्राप्तः इति अर्थे भवति, इट्स् अक्वयर्ड् जीवनं। श्वासः अवतिष्ठते वसति। अस्तु, अत्र तात्पर्यं सर्वेषां प्राणिनां मरणं स्वभावसिद्धं, तत् परिहर्तुं केनापि न शक्यते। जातस्य मरणं निश्चितमेव, किन्तु जीवनं न निश्चितं। तत् आकस्मिकम्, अकस्मात् भवति, न तु स्वभावसिद्धम्। अद्यैव जीवनं समाप्तं स्यात् अथवा श्वः, जीवितस्य पुरुषस्य मरणं भवति एव, किन्तु मृतस्य पुनः जीवितं भविष्यति इत्यत्र न निश्चयः। अतः क्षणकालमपि जीवः यदि देहे तिष्ठति तर्हि तदेव प्राणिनां महालाभः। किञ्च मरणे अपि शोकः न कार्यः, शोकः न कर्तव्यः। यतः मरणं प्राणिनां स्वाभाविकं। यावत् जीवनं सन्तोषेण जीवेत्। यतः दुर्लभं जीवनम् अस्माभिः प्राप्तम् अस्ति। सुभाषितकारः वदति, यावत् पर्यन्तं वयं जीवामः, सम्यक् जीवामः, सन्तोषेण जीवामः, एकैकक्षणं जीवामः। कारणम् एतत् दुर्लभविषयः। वयं सर्वे लाभार्थिनः। कारणं वयम् अत्र जीवनं प्राप्तवन्तः, अथवा अस्मिन् लोके, अस्मिन् कुटुम्बे, अस्मिन् स्थितौ अस्माकं जन्म अभवत् इति अस्माकं भाग्यम्। अतः एकैकक्षणं वयं जीवामः। मरणविषये चिन्तनमेव नावश्यकं। मरणं तु भवति एव, किन्तु जीवनं कदा समाप्तः भवति इति वयं न जानीमः। अतः एकैकक्षणं उत्तमतया जीवामः इति सुभाषितकारः वदति। अत्र किमपि सन्देहः अस्ति वा? सन्देहः अस्ति चेत् कृपया पृच्छतु, नो चेत् वयम् अग्रिमसुभाषितं प्रति गच्छामः। अनेकशास्त्रं बहुवेदितव्यम्, अल्पश्च कालो बहवश्च विघ्नाः, यत्सारभूतं तदुपासितव्यम्, हंसो यथा क्षीरमिवाम्बुमध्यात्। हंसो यथा क्षीरमिवाम्बुमध्यात् दृष्टान्तम्। अस्तु, पदविभागं कुर्मः। अनेकशास्त्रं बहु वेदितव्यम्, अल्पः च कालः, बहवः च विघ्नाः, यत् सारभूतं तत् उपासितव्यम्, हंसः यथा क्षीरम् इव अम्बुमध्यात्। अम्बु इत्युक्ते जलं, सामान्य अर्थः। बहूनि शास्त्राणि सन्ति, तानि सर्वाणि अध्येतुं समये एव नास्ति। तन्मध्ये बहु विघ्नानि अपि सम्मुखीकरणीयानि इति स्थितिः। अतः यथा हंसः जलेन मिश्रितात् दुग्धात् केवलं क्षीरमेव स्वीकरोति, तथैव वयमपि अधिकान् सारभूतान् विषयान् एव ज्ञातुं प्रयत्नं कुर्मः। अन्वयः,
अनेकशास्त्रं बहुवेदितव्यं कालः च अल्पः विघ्नाः च बहवः यत् सारभूतं तत् उपासितव्यं यथा अम्बुमध्यात् क्षीरम् इव। अत्र बहु वाक्यानि सन्ति। अनेकशास्त्रम् अस्माभिः ज्ञातव्यम्, अधिकं वेदितव्यं, ज्ञातव्यं। कालः तु अल्पः एव, अधिकः नास्ति, विघ्नाः बहवः। अतः यत् सारभूतं सर्वं पठितुम् एकजन्म न पर्याप्तं भवति। अतः यत् यत् उत्तमं, यत् श्रेष्ठं तदेव वयं पठामः, सर्वं पठामः इति भवति चेत् कालः नास्ति, अनन्तरम् अधिक विघ्नाः भवन्ति, अन्यकार्याणि अपि भवन्ति। इति कारणात् वयं चित्वा यत् अस्माकं लाभाय भवति, अस्माकम् उद्धरणाय भवति, तत्र एव अस्माकं श्रद्धा भवतु इति सुभाषितकारः वदति। तात्पर्यं जातेन मनुष्येन बहूनां शास्त्राणां विषये यावत् शक्यते तावत् अध्येतव्यं। तद्विषये विलम्बः न करणीयः, यतः कालः बहु अल्पः। अपि च सत्कार्याणां विघ्नाः अपि बहवः भवन्ति। यथा केनचित् कविना उक्तं क्षणशः विद्यां साधयेत् इति, तथैव कृत्वा शास्त्र अध्ययन समये अपि सारभूतम् अतिप्रधानम् एव ज्ञातुम् अधिकः प्रयत्नः करणीयः। जलेन मिश्रितं क्षीरम् एकस्मिन् पात्रे अस्ति चेदपि अंशः यथा क्षीरमेव स्वीकरोति तथा अध्ययन समये अनुपयुक्तः अप्रधानः वा भागः परित्यक्तव्यः। दृष्टान्तः, यथा हंसः चयनं कृत्वा यत् उत्तमम् अस्ति तदेव स्वीकरोति, क्षीरमेव स्वीकरोति, जलं त्यजति। तादृशं वयमपि किम् अध्येतव्यम् इति चयनं कृत्वा उत्तमग्रन्थान् पठामः, उत्तमविषयान् ज्ञातुं प्रयत्नं कुर्मः। सर्वं भवतु इति चिन्तनं यद्यपि उत्तमं, तद् न साध्यं। कारणम् अस्माकं हस्ते समयः परिमितः, अनन्तरं विघ्नाः अपि भवन्ति। अतः सारभूतविषये अस्माकं श्रद्धा भवतु इति सुभाषितकारः वदति। अत्र किमपि सन्देहः अस्ति वा? सन्देहः अस्ति चेत् कृपया पृच्छतु, नो चेत् वयम् अग्रिमसुभाषितं प्रति गच्छामः। प्रणयो मरणान्तः स्यात् कोपस्तु क्षणभङ्गुरः उपदेशो यथा कालम् उद्देशो न कदाचन। प्रणयः इत्युक्ते स्नेहभावः। मरणान्तः स्यात् कोपः तु क्षणभङ्गुरः। क्षणभङ्गुरः इत्युक्ते क्षणेन भग्नं भवति, फ्रजैल् इति अर्थे भवति। उपदेशः यथा कालं, विद्वेषः इत्युक्ते द्वेषः, न कदाचन। सामान्य अर्थः स्नेहः आजीवनम् अर्थात् मरणपर्यन्तं भवेत्, कोपः क्षणमात्रं भवेत्। कोपः न भवति चेत् अत्युत्तमम्। अवश्यं चेत् उचितसमये एव उपदेशं कुर्मः। द्वेषभावः तु अस्माकं मनसि
कदापि न भवतु। वयं सर्वदा प्रीत्या व्यवहरामः। अन्वयः प्रणयः मरणान्तकः स्यात्, कोपः तु क्षणभङ्गुरः स्यात्, उपदेशः यथा कालं स्यात्, विद्वेषः कदाचन न स्यात्। प्रणयः इत्युक्ते स्नेहः, मरणान्तकः इत्युक्ते आमरणम् अन्तिमपर्यन्तम्। अनन्तरं क्षणभङ्गुरः, क्षणकालमात्रं भवतु, अतः बहु फ्रजैल् भवतु। उपदेशः बहु परिचितपदम्। विद्वेषः इत्युक्ते द्वेषभावः। अस्तु, तात्पर्यम् अस्माकं जीवने स्नेहः आजीवनं भवेत्। यदि वयं स्नेहं न कुर्मः तर्हि जनाः अपि अस्मासु स्नेहं न्यूनीकुर्वन्ति। अतः जीवने सदा अपि स्नेहः भवेत् एव। किन्तु कोपः क्षणकालमात्रं भवेत्। कोपः यदि दीर्घकालं तिष्ठति तर्हि द्वेष असूयादयः द्वेष असूयादयः दुर्गुणाः अस्मासु वासं कुर्वन्ति। अतः आगतः कोपः प्रयत्नेन क्षणमात्रेण एव निवारणीयः। यदि सर्वदा अपि उपदेशमात्रं क्रियते तर्हि जनाः अस्मासु अनादरं प्रकटयन्ति। अतः यदा आवश्यकं तदा एव योग्यकाले उपदेशः करणीयः। विद्वेषः तु जीवने कदापि न करणीयः एव। एवं सदा स्नेहं प्रदर्शयन्तः, द्वेषं कदापि अकुर्वन्तः, आगतं कोपं क्षणकाल अभ्यन्तरे एव विस्मरन्तः, यथा कालं यथोचितम् उपदेशं कुर्वन्तः यदि वयं जीवेम तर्हि अस्माकं जीवनम् उत्तमं स्यात्, उत्तमं भवति। अतः सुभाषितकारे किं वदति, अन्तिमकालपर्यन्तं स्नेहेन व्यवहरामः, कोपः न भवतु, सर्वदा उपदेशं न करोतु। कः इच्छति उपदेशम्? अतः उचितकाले करोतु, तदपि यावत् आवश्यकं तावत् करोतु, सर्वदा उपदेश मोड् मध्ये न भवतु। अनन्तरं यस्य कस्यापि उपरि द्वेषः असूया इति नेगेटिव् विषयाः न भवन्तु, तदेव उत्तमजीवनम् इति सुभाषितकारः वदति। अत्र किमपि सन्देहः अस्ति वा? सन्देहः अस्ति चेत् पृच्छतु, नो चेत् वयम् अग्रिमसुभाषितं प्रति गच्छामः। कामान् दुग्धे विप्रकर्षयत्यलक्ष्मीं, कीर्तिं सूते दुष्कृतं या हिनस्ति, तां चाप्येतां मातरं मङ्गलानां, धेनुं धीराः सूनृतां वाचमाहुः। कामान् दुग्धे विप्रकर्षति अलक्ष्मीं, कीर्तिं सूते दुष्कृतं या हिनस्ति, तां च अपि एतां मातरं मङ्गलानां, धेनुं धीराः सूनृतां वाचम् आहुः। सामान्यतः सज्जनानाम् आशीर्वादः अस्माकं इच्छाः पूरयति, अनिष्टं दारिद्र्यं दूरीकरोति, यशः उत्पादयति, दुष्कर्म
च नाशयति। अतः सज्जनानाम् अमृतवाक् मंगलदात्री साक्षात् कामधेनुः एव इति पंडिताः वदन्ति। वाक् अत्र सूनृता सूनृता इत्युक्ते प्लीजिंग वर्ड्स, ग्लैडनेस, जॉय, काइंडनेस, ये सर्वं सूनृता। तात्पर्यम् लोके सर्वैः सज्जनानां सहवासं प्राप्तुं यत्नः करणीयः। तेषां सम्पर्केण अस्माकम् अनेके उपकाराः भवन्ति। सर्वेषां मङ्गलानां जननी इव स्थिता एषा तथां वाणी कामधेनुः इव अस्माकं सर्वाः इच्छाः पूरयति, अनिष्टात् अस्मान् दूरीकरोति। अतः एव पंडिताः सज्जनानां वाचं कामधेनुं वदन्ति। पंडितानाम् आशीर्वादः, ज्येष्ठानाम् आशीर्वादः, तस्य महत्त्वम् अत्र सुभाषितकारः वदति। सर्वं किं करोति तद् आशीर्वादः? यत् यत् कामान् इत्युक्ते इच्छामः तत् सर्वं ददाति, दुग्धे ददाति। अनन्तरम् अलक्ष्मी, अलक्ष्मी इत्युक्ते दरिद्रता, तद् दूरीकरोति। कीर्तिं प्रसूते, सूते इत्युक्ते प्रसूते, कीर्तिं यच्छति। अनन्तरं दुष्कृतं किमस्ति? दुष्कृतम् इत्युक्ते अस्माकं दुष्टकार्यम् अथवा पापं किमपि नेगेटिव् तत्सर्वं किमस्ति? दूरीकरोति। तादृश वाक् ज्येष्ठानाम् उत्तमानां सतां वाक् धीराः पंडिताः वदन्ति साक्षात् कामधेनुः इति। अतः मङ्गलानां मातरं, कामधेनुः इत्युक्ते मङ्गलानां माता, सा सर्वं ददाति, मङ्गलं ददाति। अत्र एक दृष्टान्तं, सज्जनानाम् आशीर्वादः वाक् कामधेनुः इव। तेषाम् आशीर्वादं वयं प्राप्नुमः, तन्निमित्तं प्रयत्नं कुर्मः, तेषां सत्सङ्गे भवामः इति सुभाषितकारः वदति। वाक् इत्युक्ते अत्र आशीर्वादः इति वयं स्वीकुर्मः, वाणी वाक्। अत्र किमपि सन्देहः अस्ति वा? सन्देहः अस्ति चेत् कृपया पृच्छतु, नो चेत् अहम् एतत् क्लोस् करोमि। महान् सन्तोषः। वयं समापितवन्तः। अद्य अस्माकम् अन्तिमवर्गः। मम महान् सन्तोषः, भवन्तः सर्वे उत्साहेन पठितवन्तः। अनन्तरं अहं पश्यन् अस्मि भवतां श्रद्धा अस्ति। अनन्तरं मम अपि महान् आनन्दः। भवन्तः सर्वे अत्र अस्मिन् वाट्साप् गणे भवन्तु, कारणम् अत्र एव सूचनाः मिलन्ति। अनन्तरं भवतः किमपि एक संशयः अस्ति चेत् अत्र वाट्साप् गणे स्थापयन्तु। सम्यक् प्रिपेर् कुर्वन्तु। परीक्षा अत्यन्तं सुलभा भवति। इदानीं किमपि अहं न पठितवान्, अत्र गत्वा अहं लिखामि, केवलम् अत्र वर्गे अहं मम उपस्थितिः आसीत् अथवा वर्गे न उपस्थितिः, किन्तु एतद् चलचित्रं वीडियो दृष्टवान्, पर्याप्तं, निश्चयेन उत्तीर्णाः भवन्ति। पोस्ट्पोन् कुर्मः चेत् किं भवति? यद् यत् वयं पठितवन्तः सर्वं विस्मरणं भवति। अनन्तरम् अत्र वातावरणं भिन्नं भवति, पुनः भवन्तः न जानन्ति, सम्पर्कः नष्टः भवति। इदानीं भवन्तः एकगणे सम्पर्करीत्या तिष्ठन्ति। इदानीं यदा यावत्पर्यन्तं एतद् भवति, यदा अस्माकं परीक्षा भवति, तदनन्तरम् अत्र अङ्कान् मिलन्ति,
अनन्तरं सूचना भवति भवन्तः कस्मिन् स्तरे उत्तीर्णाः इति, तदनन्तरं सर्टिफिकेट् वितरणं, तावत्पर्यन्तमेव एषः गणः अस्ति किल। तदनन्तरम् अग्रिमचक्रे पुनः नूतनगणः भवति, कुत्र गन्तव्यं भवन्तः न जानन्ति। अनन्तरं एतत् पुनः एतत् रिओपनिङ्ग् न्यू रिन्यूवल् तद् बहु विलम्बेन भवति। तावत्पर्यन्तं कुत्र वर्गे अस्ति, कुत्र भवितव्यं सर्वं पृष्ट्वा आगन्तव्यम् इति स्थितिः भवति किल। तद् तस्य अपेक्षया इदानीमेव वयं समयः अस्ति। यत् अहं प्रेषितवान् सर्वम् अस्माकं कार्यकर्तृभिः निर्मित PDF एकवारम् उपविश्य पश्यतु, पठतु, अनन्तरं तत्र गच्छतु। अनन्तरं यदा अहं परीक्षां लिखितवान् कोविदः, तस्मिन् समये अन्यभाषया किमपि न लेखनीयम् इति आसीत्, सर्वं संस्कृतमेव कोविदस्तरे। इदानीम् अहं प्रश्नपत्रं पश्यामि, तत्र केचन विषयान् भवन्तः आङ्ग्लभाषया तमिळ्भाषया अपि लेखितुं शक्नुवन्ति इति अस्ति अत्र। एतत् लाभाय भवति। कदा एतत् परिवर्तनं भवति? अतः अनन्तरं प्रयत्नं कुर्वन्तु। आङ्ग्लभाषया लिखति चेत् अत्र अधिक अङ्कान् न मिलन्ति। कारणम् अरे एतत् संस्कृतपरीक्षा, संस्कृतेन लिखतु, अत्र दोषाः भवन्ति चेदपि ते सन्तोषेण अधिक अङ्कान् यच्छन्ति। किन्तु आङ्ग्लभाषया वा तमिळ्भाषया लिखति चेत् पूर्णतया भवन्तः सम्यक् अवगतवन्तः वा इति पश्यति, तदनन्तरं पूर्ण अङ्कान् न यच्छन्ति एव। कारणं किमर्थं तमिळ्भाषया लिखति अथवा आङ्ग्लभाषया लिखति? संस्कृतेन पञ्चवाक्यानि लेखितुं सामर्थ्यं नास्ति इति भवन्तः स्वयं प्रकटयन्ति किल। अतः दोषेण भवतु, पञ्चवाक्यानि लिखन्ति चेत् निरीक्षकः सन्तुष्टः भवति, अधिकम् अत्र दातव्यम् इति सः अन्वेषणं करोति। किन्तु अन्यभाषया लिखति चेत् कुत्र न्यूनीकुर्मः इति पश्यन्ति। अतः भिन्नरीत्या भवति। अहम् आप्शन् अस्ति, लिखन्तु, किन्तु तथापि मध्ये मध्ये संस्कृतेन अपि एकवाक्यं वा वाक्यद्वयं वा लिखन्तु। पूर्णतया A to Z आङ्ग्लभाषया लिखन्ति चेत् आङ्ग्लपरीक्षा न किल। अस्माकं वयं किमर्थम् अत्र आगताः? संस्कृतं पठितुम् आगताः, आङ्ग्लं पठितुम् अत्र वयम् आगच्छामः वा? अस्माकम् उद्देशः तादृशं नास्ति। अनन्तरम् एतद् IAS एग्जामिनेशन् नास्ति, अत्र उत्तीर्णः भवति चेत् अत्र उद्योगप्राप्तिः इति किमपि अस्ति वा? तदपि नास्ति। अतः अस्माकम् एकमेव लक्ष्यम्, अहं संस्कृतं जानामि, तन्निमित्तं मम समयः एकैकस्य समयः सामान्यः नास्ति इदानीन्तनकाले। भवन्तः गृहिण्यः अन्य यत्र कुत्रापि कार्यं कुर्वन्तः सन्ति, युवकाः युवत्यः बहवः सन्ति, सर्वेषां कालः अन्यरीत्या काम्प्रमैस् एव भवति। अतः किमर्थं वयं तादृशं कृतवन्तः? किमर्थम् अत्र एकघण्टा अथवा घण्टाद्वयं प्रति वर्गे? कारणं संस्कृतज्ञानप्राप्तिः, तदेव अस्माकं प्रयोजनं। तद् नास्ति चेत् वृथा अस्माकं समये गच्छति इति स्थितिः भवति किल। भवन्तः सम्यक् पठितवन्तः, अनन्तरं विश्वासः आवश्यकः। कदाचित् आञ्जने एव वयं भवामः, अस्माकं सामर्थ्यम् अस्ति किन्तु वयं न जानीमः सामर्थ्यम् अस्ति इति, अतः वयं त्यजामः। तादृशं न भवतु इति मम प्रार्थना। अनन्तरम् अन्य एकः, लिखतु। किं भवति? अनुत्तीर्णः भवति चेत् भवतु। इदानीमेव स्वयं किमर्थं निर्णयः करणीयः अहम् अनुत्तीर्णः अथवा अनुत्तीर्णा भवामि इति? परीक्षा एकः अभ्यासः किल, तदपि लेट् इट् बि टेस्ट्, यु टेक् एक्चुअल् टेस्ट्, लिखतु। तत्र किञ्चित् ज्ञानं भवति किल, एकैकक्षणं वयं ज्ञानार्जनं कुर्मः किल, तदेव एक एक्स्पीरियन्स्। तन्निमित्तं लिखन्तु। अनन्तरं परीक्षा मध्ये कदाचित् ईसी पेपर् भवति, यत् यत् वयं पठितवन्तः अथवा यत् वयं जानीमः तद् भवति, अतः अधिक अङ्कान् मिलति, अनन्तरं वयम् उत्तीर्णः भवामः, उत्तममेव किल। अस्तु, अन्ये किमपि प्रष्टव्यं वा? पृष्टव्यं चेत् कृपया पृच्छतु,
नो चेत् वयं समापयामः। एतत् वाट्साप् गणं न त्यजन्तु, कारणं तदेव लिङ्किङ्ग् पिन्। परीक्षापत्रम् अत्र एव स्थापितं भवति। वैयक्तिकम् एतद् मेल् द्वारा वा अथवा वैयक्तिक वाट्साप् द्वारा वा न मिलति एव। अत्र अस्मिन् गणे एव कोविदपत्रम् अत्र अस्मिन् गणे एव भवति। भवन्तः अत्र अस्मिन् गणे योजिताः इति कारणात् अत्र एव प्रश्नपत्रप्राप्तिः। किमपि सन्देहः चेत् पृच्छतु, नो चेत् वयं शान्तिमन्त्रेण समापयामः। संदेहं न महोदय, बट बहु बहु सम्यक् आपका, I mean, I want to thank you so much. Very nicely you have taken. Thank you so much. महान् सन्तोषः। Thank you. बहु धन्यवादः महोदय. Your words are truly inspiring. We really enjoyed message would have been really important for many people, because many people would have been thinking so much portion is there. Katham aham likamah. So, and the thought completely you removed, because your message was very powerful and very clear. बहु धन्यवादः महोदय. बहु धन्यवादः महोदय. महान् सन्तोषः। You explained each and every word you have explained so clearly. सन्देहः किमपि नास्ति महोदय. प्रयत्नं करोमि. सम्यक् अङ्कान् प्राप्तुं वयं सर्वे प्रयत्नं कुर्वामः। मम आशीर्वादः तन्निमित्तं। समापयामः वा? सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्ति।